हेलो फ्रेंड्स, वेलकम टू लेट्स रिवाइज विथ मी चैनल। आज हम चरक निदान स्थान के श्लोक देखेंगे। चरक निदान 1, ज्वर निदान अध्याय, निदान पंचक। इह खलु हेतु निमित्त आयतन कर्ता करणम प्रत्यय समुत्थानम निदानम इत्यन अर्थांतरम तत्त्रिविधम असात्मेन्द्रियार्थ संयोग प्रज्ञापराधः परिणामश्चेति व्याधिपर्याय तत्र व्याधि आमयोः गद आतंको यक्ष्माज्वरो विकारो रोग इत्यनर्थान्तरम्। निदान तत्र निदानं कारणम् इत्युक्तम् अग्रे। पूर्वरूपं प्राग् उत्पत्तिलक्षणं व्याधेः। रूप प्रादुर्भूतलक्षणं पुनर्लिङ्गं तत्र लिङ्ग आकृतिलक्षणं चिह्नं संस्थानं व्यञ्जनरूपम् इत्यनर्थान्तरम्। उपशयः पुनर्हेतुव्याधिविपरीतानां विपरीतार्थकारिणां च औषध आहारविहाराणाम् उपयोगः सुखानुबन्धः। संप्राप्ति जाति आगति इत्यनर्थांतरम व्याधि। जीर्ण ज्वर में घृत का महत्व। यथा प्रज्वलितं वेश्म परिषिञ्चन्ति वारिणा नराः शान्तिम् अभिप्रेत्य तथा जीर्ण ज्वरे घृतं स्नेहात् वातं शमयति शैत्यात् पित्तं नियच्छति घृतं तुल्यगुणं दोषं संस्कारोत्तु जयेत्कफम्। नान्यः स्नेहस्तथा कश्चित् संस्कारम् अनुवर्तते यथा सर्पे रतः सर्पि सर्वस्नेहोत्तमं मतम्। चरक निदान 2, रक्तपित्त निदान अध्याय। उभयगत रक्तपित्त की असाध्यता न हि संशोधनं किंचित् तस्य प्रतिमार्गं च हरणं रक्तपित्ते विधीयते। रक्तपित्त की प्रत्याख्यता यानी चिकित्सा का निषेध। तत्र असाध्यं परित्याज्यं याप्यं यत्नेन यापयेत् साध्यं च अवहितं सिद्धये भेषजे साध्येत भिषक। चरक निदान 4, प्रमेह निदान अध्याय। प्रमेह के प्रकार। त्रिदोष प्रकोप निमित्तां 20 प्रमेहा भवन्ति विकाराश्च अपरिसंख्येयाः। तत्र यथा त्रिदोष प्रकोपः प्रमेह अभिनिवर्तयति तथा अनुव्याख्यासामः रोग उत्पत्ति और अनुत्पत्ति की रीजन्स हेतु। यह खलु निदान दोष दुष्य विशेषेभ्यो विकार विघात भाव अभाव प्रतिविशेषा भवन्ति रोगोत्पत्तिक्रम। यदा हेते त्रयो निदानादिविशेषाः परस्परं नानुबन्धन्य अथवा कालप्रकर्षाद् बलीयांसो अथवा अनुबन्धन्ति न तदा विकार अभिनिवृत्ति चिराद्वात् अप्य अभिनिवर्तन्ते तनवो वा भवत्य यथोक्त सर्वलिंगा वा विपर्यये विपर्यिताः इति सर्वविकार विघात भाव अभाव प्रतिविशेषा अभिनिवृत्ति हेतु भवत्युक्तः। प्रमेह उपद्रवास्तु खलु प्रमेहीनां तृष्णा अतिसार ज्वर दाह दौर्बल्य अरोचक अविपाक पूति मांसपीडका अलिजि विधृति आड्यश्च त्वक्प्रसंगात् भवति। चिकित्सा तत्र साध्यान् प्रमेहान् संशोधनै उपशमैः यथार्ह उपपादयत् चिकित्सदेति। चरक निदान 5, कुष्ठ निदान। कुष्ठकारक 7 द्रव्ये। सप्तद्रव्याणि कुष्ठानां प्रकृतिविकृति आपन्नानि भवन्ति तद्यथा त्रयो दोषा वातपित्तश्लेष्मणः प्रकोपणविकृता दुश्चश्च शरीरधातव त्वक् मांस शोणितलसिका चतुर्धा दोषोपघातविकृता इति। एतत् सप्तानां सप्तधातुकमेव अंगतमाचननं कुष्ठानाम् अतः प्रभवान्य अभिनिवर्तमानानि केवलं शरीरम् उत्पतन्ति। कुष्ठ के प्रकार और उसमें दोष विशेष। इह वातादिषु त्रिषु प्रकुपितेषु त्वगादिश्चतुरः प्रदुषयस्तु वाते अधिकतरे कपालकुष्ठम् अभिनिवर्तन्ते। पित्ते त्वम् औदुम्बरं श्लेष्मनिमण्डलकुष्ठं वातपित्तयोरुश्च जिह्वं पित्तश्लेष्मणो पुण्डरीकं श्लेष्ममारुतयो सिध्मकुष्ठं सर्वदोषाभिवृद्धयो काकणकम् अभिनिवर्तते। एवमेव सप्तविधः कुष्ठविशेषा भवति। स चैव भूयस्तरमतः प्रकृतौ विकल्पमानायां भूयसीं विकारविकल्पं संख्याम् आपद्यते। चरक निदान 6, शोषनिधान। इह खलु चत्वारि शोषस्य आयतनानि भवन्ति तद्यथा साहसं सन्धारणं क्षयो विषमाशनम् इति। साहस निषेध। साहसं वर्जयेत् कर्म रक्षज्जीवितमात्मनः जीवनं हि पुरुषस्त्विष्टं कर्मणः फलमश्नुते। शरीर प्राधान्य।
सर्वमन्यत् परित्यज्य शरीरमुपपालयेत् तद्भावे हि भावानां सर्वाभावशरीरिणाम्। आहारा का सर्वश्रेष्ठ सार शुक्र। आहारस्य परं धाम शुक्रं तद्रक्षमात्मनः। क्षयो ह्यस्य बहून् रोगान् मरणं वा नियच्छति। विषमाशं त्याज्य हिताशि स्यान्मिताशि स्यात् कालभोजी जितेन्द्रिय। पश्यन् रोगान् बहून् कष्टान् बुद्धिमान् विषमाशनात्। एकादशरूप राजयक्ष्मा। अत ऊर्ध्वम् एकादशरूपाणि तस्य भवन्ति तद्यथा शिरसः परिपूर्णत्वं, कास श्वास स्वरभेदः, श्लेष्मनश्चर्दनं, शोणितष्ठीवनं, पार्श्वसंरोचनम्, अंसावमर्द, ज्वर, अतिसार, अरोचकश्चेति। चरकनिदान 7 उन्माद निदान अध्याय। उन्माद भेद। इह खलु पंच उन्मादा भवन्ति तद्यथा वातपित्त कफसन्निपात आगन्तु निमित्ता। प्रत्यात्मलक्षणे उन्मादं पुनः मनोबुद्धिसंज्ञाज्ञान स्मृति भक्तिशील चेष्टा आचार विभ्रमं विद्यात्। आगन्तु उन्माद हेतु तस्य च हेतुः प्रज्ञापराध एव इति भगवान् पुनर्वसु आत्रेय। आगन्तु उन्माद लक्षणे तस्य मनिरूपाणि भवन्ति तद्यथा अत्यात्मबलवीर्य पौरुषपराक्रम ग्रहणधारण स्मरण ज्ञान वचन विज्ञानानि अनित्यश्च उन्मादकालः। आगन्तु उन्माद कारण स्वकर्म। नैव देवा न गन्धर्वा न पिशाचा न राक्षसाः न चान्ये स्वयं क्लिष्टम् उपक्लिश्यन्ति मानवं। सत्त्वेनम् अनुवर्तन्ते क्लिश्यमानं स्वकर्मणा न च तद्धेतुकक्लेशो न ह्यस्ति कृतकृत्यता। प्रज्ञापराधत सम्प्राप्ते व्याधौ कर्मजः आत्मनः नाभिशंसेद्बुधौ देवानं पितॄणाम् अपि राक्षसान्। आत्मानमेव मन्येत कर्तारं सुखदुःखयोः तस्मात् श्रेयस्करं मार्गं प्रतिपद्येत नोत्रसेत्। चरकनिदान 8 उपस्मार निदान अध्याय। प्रकार। इह खलु चत्वारो अपस्मारा भवन्ति वातपित्तकफसन्निपातनिमित्ताः। प्रत्यात्मलक्षणे अपस्मारं पुनः स्मृतिबुद्धिसत्त्वसंप्लवाद् विभत्सचेष्टा आवस्थिकं तमः प्रवेशम् आचक्षते। निदानार्थकरो रोगस्य अपि उपजायते तद्यथा ज्वरसन्तापाद् रक्तपित्तम् उदीर्यते रक्तपित्तात् ज्वरस्ताभ्यां शोषश्च अपि उपजायते। प्लीहाभिवृद्ध्या जठरं जठराश्छोत एव च अर्शोभ्यो जाठरं दुःखं गुल्मश्च अपि उपजायते। प्रतिश्यायात् भवेत् कासः कासात् सञ्जायते क्षयः क्षयो रोगस्य हेतुत्वे शोषस्य अपि उपजायते। चिकित्सा निर्दोषस्वरूप। प्रयोगः शमयेत् व्याधिं यो अन्यम् अन्य उदीरयेत् नासौ विशुद्धः शुद्धस्तु शमयेत् न कोपयेत्। रोग प्राधान्य। ते पूर्वकेवला रोगाः पश्चात् हेत्वर्थकारिणः उभयार्थकरा दृष्टा तथैव एकार्थकारिणः। कश्चिद्धि रोगो रोगस्य हेतुर्भूत्वा प्रशाम्यति न प्रशाम्यति चाप्यन्यो हेतुत्वं कुरुते अपि वा। एवं कृच्छ्रतमानुरूणां दृश्यन्ते व्याधिसङ्कराः प्रयोग अपरिशुद्धत्वात्तया च अन्यो अन्यसम्भवात्। साध्यसाध्यत्व। सुखसाध्यः सुखोपायः कालेनाल्पेन साध्यते कृच्छ्रसाध्यस्तु यत्नेन महता चिरात्। याति नाशेषतां व्याधिः असाध्यो याप्यसन्नितः परो असाध्यक्रिया सर्वाः प्रत्याख्येयो अतिवर्तते। न असाध्यः साध्यतां याति साध्यो याति त्वसाध्यतं पाद उपचाराद्वै वादा यान्ति भावान्तरं कदा। तिर्यक दोष उपचार। प्रायः तिर्यगता दोषाः क्लेशयन्त्यान्तु रांश्चिरं तेषु न त्वरया कुर्यात् देहाग्ने बलवितकर्यां। प्रयोगैः क्षयेद्वातान् सुखं वा कोष्ठमानयेत् ज्ञात्वा कोष्ठप्रपन्नास्तान् यथासन्नं हरेद्बुधः। धन्यवाद।